बिना जापेन ओम वरुणस्य दम्भ मनसि वरुणस्य अस्कम्भ सर्जनिस्थो वरुणस्य ऋत सदन्यसि वरुणस्य ऋत सदनमसि वरुणस्य ऋत सदनमासीत्। सोमि क्षेमं वाप्नोति सर्वमेवं न संशय कृष्णायां वा चतुर्दश्यां संज्ञा वा समाहिता जय गंगा जल। ददाति प्रतिनाति ओम गंगाद्याः सरितः सर्वाः समुद्रश्च सरांसि च सर्वे समुद्राः सरितः तीर्थानि जलदा नदाः आयान्तु यजमानस्य दुरितक्षय कारकाः। ज्ञात्वा प्रारभ्य गुरुर्विकालो गुरुदानो विनश्यति ततो ज्ञातेव सम्पन्नमिदं प्राप्यते बुधे सौभाग्यादि यत् किञ्चित् दृश्यते ललनाजने तत् सर्व तत्प्रसादेन तेन जप्यमिदं शुभं शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पदि रुचिकै भवत्येव समग्रापि ततः प्रारभ्यमेव तत् ऐश्वर्यप्रसादेन सौभाग्यारोग्य सम्पदा सद्गृहाणि परो मोक्षः श्रूयते शान्तिं। ॐ महामायार्पणम् अस्तु जगदम्बा चरणार्पणम् अस्तु। ॐ विश्वेश्वरी जगद्धात्री सृजसंहारकारिणीं निद्रां भगवते विष्णोरतुलां तेजसः प्रभो ब्रह्मोवाचः त्वं स्वाहा त्वं सदा त्वं हि भगटकारः स्वरात्मिकाः सुधा त्वमक्षरे नित्ये स्थिता मात्रात्मकस्थिता तन्मात्रा स्थिता नित्यायानुचार्या विशेषता त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा त्वयेत धार्यते विश्वं त्वयेत सिद्ध्यते जगत् त्वयेत पाल्यते देवी त्वमसन्ते सर्वदा विशिष्टो सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संगतिरूपान्ते जगदोष्ये जगन्मये महामाया महाविद्या महामोहा स्मृतिः महामोहा च भवति महादेवी महासुरी प्रकृतिस्थितं सर्वस्य गुणत्रय विभावनी कालरात्रि महारात्रि मोहरात्रिश्च दारुणा ओम हिरण्यगर्भः संवर्तताग्रे भूतस्य जातः पतिरेक आसीत् स प्राधार पृथिवीं द्या मुतेमां कस्मै देवाय हविषा विधेम। परापराणां पञ्चपल्लव। यत्किञ्चित् क्वचिदस्तु संसदाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं कियस्यसे तदा यया त्वया जगत्तस्ता जगत् पाल्यति यो जगत् शोकनिद्रावसंहिता कस्त्वां स्तोतुमेश्वर विष्णु शरीरग्रहणमनुसारेव च सारितास्ते यतो तस्त्वां संस्तोतु शक्तिमात्मवे सा त्वं सम्प्रलापेश्वरा देवी संस्कृता यो यतो दुरासक्रावसो प्रबोधं च जगत्स्वामी तामुच्युतो बोधस्य ओम ये वृक्षेषु शशिपिञ्जरा नीलग्रीवा विलोहिता तेषां सहस्रयोजनेव धन्वानि तन्मसि। ओम अम्बे अम्बिके अम्बालिके सर्वे वै देवादेवी उपस्थन्तु गादितां महादेवी सा प्रवीतं अहं परमस्वरूपमितः प्रकीर्ति जगत्शून्यं चाशून्यं च अहमानन्दानानन्दो अहं विज्ञान विज्ञाने अहं ब्रह्म ब्रह्माणि वेतव्ये अहं पञ्चभूतानि अहम् अखिलं जगत् वेदोऽहं वेदोऽहं विद्याहं विद्याहम् अजाहं नजाहम् सोना पृथिवी नो भवा यक्षानः शर्म सप्रथा अहं मित्राग्निः अहमानुष्णाबुभौ अहं सोमं त्वष्टारं पूषणं भगं दधामि अहं विष्णुमुरक्रमं ब्राह्मणमुत प्रजापतिं दधामि अहं दधामि दर्विनं हविष्मते सुप्रापे यजमानाय सुब्रन्ते अहं सराक्षे सङ्गमने वसूनां चक्रतुषे प्रथमाः यज्ञानाम् अहं तुजैति धर्मस्य मूर्धनमस्य योनि सतमन्ता समुद्रे य एवं वेदं स देवी साम्बसं तदेव नमो देवी महादेवी सत्यं नमः प्रजते भद्राय कामाग्निवर्णा ज्वलन्ति कर्म फले सुतुष्टां दुर्गा देवी शरणं प्रपद्यामहे सुराणां गायत्र्यै ते नमः। देवी वाचमञ्जन्तं देवस्तां विश्वरूपां प्रसवो वदन्तीं। कालरात्रि परमस्पदां वैष्णवी स्कन्दमातरं सरस्वती मरीतिं रक्षुदोहितं नमामः। महालक्ष्मी च विद्महे सर्वशक्त्यै च धीमहि तन्नो देवी प्रचोदयात्। आदित्यं आदित्यं हरनिष्ठं दक्षया दोहितां तपः तां देवी अन्यजायतां भद्रामृतबन्धवः कामो योनि कमलाः वज्रपाणि गृहाः मातरिस्वना परमिन्दः पुनर्भया सकला माया च पुनरुदेशां विश्वमादितिं विषयोमः एकात्मशक्तिः एका विश्वमोहनी पाशाङ्कुशधनुर्बाणधरा एका श्रीमहाविद्या च एवं वेदना शोकं तरति। नमस्ते नमस्ते अस्तु भगवते मातरसमारम्भा सर्वतः सैषैकादश रुद्रा सैषा द्वादश विद्या सैषा विश्वदेवाः सोमपा अश्वमोपा असोमपाश्चः सैषा यातु दानाः असुरा रक्षांसि पिशाचा यक्षा सिद्धाः सैषा सत्त्वरजस्तमासिं सैषा ब्रह्म विष्णु रुद्ररूपिणी सैषा प्रजापतीन्द्रमनवः सैषा ग्रहनक्षत्रे ज्योतिषिम्ह कालकाष्ठादिकालरूपिणी तामहं प्रणौमि नित्यं पापहारिणी देवी मुक्ति मुक्तिप्रदायिनी अनन्तां विजयतां शुद्धां।